हरि ओम श्रीमनसा स्तोत्रम्। नारायण उवाच कन्या भगवती सा च कश्यपस्या च मानसी तेनेयं मनसा देवी मनसा या च दिव्यति मनसा या च दिव्यति मनसा ध्यायते या वा परमात्मानमीश्वरम् तेन सा मनसा देवी योगेन तेन दिव्यति योगेन तेन दिव्यति आत्मा राम च सा देवी वैष्णवी सिद्धयोगिनी त्रियुगं च तपस्तप्त्वा प्रश्नस्या परमात्मनः प्रश्नस्या परमात्मनः जरत्कारु शरीरं च दृष्ट्वायाम क्षीणमीश्वरः गोपीपतिर्नाम चक्रे जरत्कारुरिति प्रभुः जरत्कारुरिति प्रभुः वाञ्छितं च ददौ तस्यै कृपया च कृपानिधिः पूजां च कारयामास चकार च पुनः स्वयं चकार च पुनः स्वयं स्वर्गे च नागलोके च पृथिव्यां ब्रह्मलोकतः भ्रशं जगत्सु गौरी सा सुन्दरी च मनोहरा जगन्गौरीति विख्याता तेन सा पूजिता सची शिव शिष्या च सा देवी तेन सेवीति कीर्तिता तेन सेवीति कीर्तिता विष्णु भक्तातीव सस्वत् वैष्णवी तेन नारद नागानां प्राणरक्षित्री यज्ञे जनमे जयस्य च नागेश्वरीति विख्याता सा नागभगिनी तथा विषं संहर्तुमीशा सा तेन विषहरीति सा सिद्धं योगं हरत् प्राप तेनातिसिद्धयोगिनी महाज्ञानं च गोप्यं च मृतसञ्जीवनीं पराम् महाज्ञानयुतां तां च प्रवदन्ते मनीषिणः आस्तिकस्य मुनीन्द्रस्य माता सा च तपस्विनः आस्तिकमाता विख्याता जगत्सु सुप्रतिष्ठिता प्रिया मुनेर्जरत्कारोर्मुनीन्द्रस्य महात्मनः योगिनो विश्वपूज्यस्य जरत्कारोः प्रिया ततः जरत्कारो प्रिया ततः ॐ नमो मनसायै जरत्कारुर्जगद्गौरी मनसा सिन्धयोगिनी वैष्णवी नागभगिनी शैवी नागेश्वरी तथा जरत्कारुप्रियास्तिक माता विषहरीति च महाज्ञानयुता चैव सा देवी विश्वपूजिता सा देवी विश्वपूजिता द्वादशैतानि नामानि पूजाकाले च यः पठेत्
तस्य नागभयं नास्ति तस्य वंशोद्भवस्य च नागभीते च शयने नागग्रस्ते च मंदिरे नागयुते महादुर्गे नागवेष्टितविग्रहे इदं स्तोत्रं पठित्वा तु मुच्यते नात्र संशयः नित्यं पठेद्यस्तं दृष्ट्वा नागवर्गः पलायते 10 लक्ष जपेनैव स्तोत्रसिद्धिर्भवेर्वणाम् स्तोत्रं सिद्धं भवेद्यस्य सविसंभोक्तुमीश्वरः नागौघं भूषणं कृत्वा स भवेन्नागवाहनः नागासनो नागतल्पो महासिद्धो भवेन्नरः अथ श्रीषट्कामः श्रीब्रह्मवैवर्तमहापुराणे प्रकृतिखण्डे नारायणपुरतं मनसा स्तोत्रम्।